पुनः विषयः अस्ति दर्शनशास्त्राणां परस्परविरोधपरिहारः इति। चतुर्दशम् इदं प्रकरणम्। अस्मिन् प्रकरणे विद्यमानं विषयम् अहं यथामति तात्पर्यतः वक्तुमिच्छामि। आदौ दर्शनशास्त्राणां मध्ये विद्यमानः यः विरोधाभासः तस्य परिहारः इति तत्र उपरि शीर्षकं दृश्यते। तद्विषये आदौ अवगच्छामः। विरोध आभास निरासः ज्ञातव्यश्चेत् आदौ विरोध आभासः नाम कः इति अवगन्तव्यम्। अस्माभिः एकं पदं श्रुतं भवति हेत्वाभासः इति। हेत्वाभासः इत्युक्ते कः अर्थः? हेतुवत् आभाति परन्तु हेतुर्न इति। वस्तुतः हेतुर्न इति। एवमेव विरोधाभासः इत्यस्य कः अर्थः इत्युक्ते विरोधवत् प्रतिभाति परन्तु वस्तुतः विरोधो न इति। तत्र दर्शनशास्त्रेषु अनेकेषु विषयेषु विरोधाः सन्ति। तत्परिहारः कथम् इति विचारः अत्र कर्तव्यः अस्ति। परन्तु अत्र ग्रन्थकाराः आत्मविषयकं विचारम् एव कुर्वन्ति इति कृत्वा अहमपि तमेव विषयम् उपपादयामि। वेदान्तमतानुसारेण निरीक्ष्यमाणे उपाधिभेदात् एव जीवानां नानात्वम् उपपादयितुं शक्यते इति। अस्यां स्थितौ वस्तुतः जीवभेदः अस्ति इति कल्पनं नापेक्षितम् इति स्थितिः। उदाहरणपूर्वकम् उपपादनं क्रियते। आकाशं वस्तुतः एकम् एव वर्तते चेदपि घटः मठः इत्यादि उपाधिः यदा आगच्छति तदानीम् आकाशे नानात्वं व्यवहर्तुं शक्यते। घटावच्छिन्नः आकाशः अन्यः, मठावच्छिन्नः आकाशः अन्यः इत्येवं रूपेण व्यवहारः कर्तुं शक्यते। एवमेव जीवे अपि उपाधिभेदेन व्यवहारः कर्तुं शक्यते, भेदव्यवहारः कर्तुं शक्यते। अस्यां स्थितौ ये च दार्शनिकाः वस्तुतः जीवभेदम् अभ्युपगच्छन्ति ते अज्ञानिनः इति ग्रन्थकाराः वदन्ति। वस्तुतः अभेदः अस्ति इति ग्रन्थकाराणां हृदयम्। तत्र के किं वदन्ति, कं सिद्धान्तम् उपपादयन्ति इति संग्रहतः वदन्ति। चार्वाकाः तावत् चत्वारि यानि भूतानि सन्ति तैः उत्पन्नः यः संघातः तं संघातमेव आत्मा इति कथयन्ति। शैवाः तावत् पाशुपताः इति अस्माभिः पठितं भवति। ते तावत् शिव आख्यं कञ्चित् पदार्थम् अभ्युपगच्छन्ति, तस्य अधीने केचन जीवाः सन्ति इति अभ्युपगच्छन्ति। भागवताः तावत् प्रकृतिसहितं विष्णुम् अभ्युपगच्छन्ति, ततः भिन्नः कश्चन आत्मा अस्ति इति अभ्युपगच्छन्ति। वैशेषिकाः तावत् सगुणम् ईश्वरम् अभ्युपगच्छन्ति, अर्थात् जगत्कर्तृत्वादि विशिष्टम् ईश्वरम् अभ्युपगच्छन्ति। एवमेव क्लेशकर्मादि रहितः कश्चन ईश्वरः वर्तते, तद्भिन्नाः केचन क्लेशादियुक्ताः जीवाः सन्ति इति अभ्युपगच्छन्ति योगिनः। सांख्याः तावत् इदम् ईश्वरतत्त्वं नैव अभ्युपगच्छन्ति, पुरुषतत्त्वम् एव अभ्युपगच्छन्ति। अन्ते वेदान्तिनः तावत् एकः एव वस्तुतः आत्मा, तस्य एव उपाधिभेदात् भेदः इति इमं सिद्धान्तम् अभ्युपगच्छन्ति। एवं सिद्धान्ताः सन्ति। एकैक सिद्धान्तम् अनुसृत्य वयं विचारम् अग्रे नयामः। तत्र प्रथमं तावत् सांख्यानां विषये विचार्यते।
सांख्याः तावत् जीवानां नानात्वम् अभ्युपगच्छन्ति। जीवाः अनेके इति वदन्ति, ईश्वरतत्त्वं तावत् नैव अभ्युपगच्छन्ति। जीवः नाम कीदृशः, जीवस्य नानात्वं कथम् इत्युक्ते तत्र एका सांख्यकारिका उदाहृता अस्ति ग्रन्थकारैः। जनन मरण करणानां प्रतिनियमात् अयुगपत् प्रवृत्तेश्च पुरुषबहुत्वं सिद्धं त्रैगुण्य विपर्ययात् चैव इति। अस्य तात्पर्यमेव उच्यते जनन मरण करणानां प्रतिनियमात् इति। जननं मरणं करणम् इदं त्रयम् अवगन्तव्यमस्ति। कस्यचित् एकस्य जननं भवति, अन्यस्य तु जननं भवति इति नास्ति। अन्यस्य कस्यचित् मरणं भवति चेत् प्रथमस्य जननमेव जातमस्ति। उदाहरणार्थं चैत्रस्य जननं जातं, तावता मैत्रे किमपि न भवति। मैत्रस्य मरणं जातं, चैत्रस्तु तथैव तिष्ठति। एवं जनन मरणानां किम् अयुगपत् प्रवृत्तिः अस्ति, युगपत् प्रवृत्तिर्नास्ति। एवमेव करणानां युगपत् प्रवृत्तिर्नास्ति। इदम् एकं करणं कस्यचित् प्रवृत्तं विषयेषु, अन्यस्य करणं तावत् नैव प्रवृत्तम् इति स्थितिः। एवं जनन मरण करण प्रतिनियत नियमात् अयुगपत् प्रवृत्तेश्च पुरुष बहुत्वं सिद्धं, पुरुषाः अनेके इति सिद्धम्। अत्र एतेषां मते एकः विशेषः अस्ति, पुरुषः केवलः भोक्ता कर्ता न इति। एवं सांख्यानां सिद्धान्तः। परन्तु ईश्वरतत्त्वम् अभ्युपगच्छन्ति योगविदः। तत्र पातञ्जलं सूत्रं वर्तते, क्लेश कर्म विपाकाशयैः अपरामृष्टः पुरुषविशेषः ईश्वरः इति। क्लेशः कर्म विपाक आशयः इति पदचतुष्टयं वर्तते। क्लेशः नाम अविद्यादयः क्लेशाः, कर्माणि सुकृतकर्माणि अथवा दुष्कृतकर्माणि, क्लेशकर्म विपाकाशः, विपाकः नाम तज्जन्यं फलम्, आशयः नाम संस्कारः। एतैः विनिर्मुक्तः कश्चन ईश्वरः अस्ति इति इमे योगविदः अभ्युपगच्छन्ति। एते तावत् पुरुषाः अनेके सन्ति इति तो अभ्युपगच्छन्ति, परन्तु तेन सह एव किञ्चित् तत्त्वम् ईश्वराख्यं तत्त्वम् अभ्युपगच्छन्ति इति स्थितिः। इतः परं वैशेषिकाः तावत् एतदपेक्षया किञ्चित् अधिकम् अभ्युपगच्छन्ति जीवविषये। जीवे तावत् वस्तुतः कर्तृत्वं भोक्तृत्वम् इत्यादिकं सर्वमस्ति इति अभिप्रयन्ति नैयायिकाः वैशेषिकाश्च। तत्र मनसि एव धर्माधर्मादिकं वर्तते इति सांख्याः अभिप्रयन्ति। मनसि विद्यमानम् आत्मनि आरोपयति पुरुषः इति सांख्यानां मतं। परन्तु नैयायिकाः वैशेषिकाश्च इमं मतं न अनुमन्यन्ते। ते वदन्ति वस्तुतः आत्मनि एव धर्माधर्मादयः वर्तन्ते, आत्मनि अष्टौ विशेषगुणाः वर्तन्ते इति तेषां मतम्। एवं वैशेषिकाः आत्मानं धर्माधर्मादि विशिष्टम् अभ्युपगच्छन्ति। एतादृश जीवस्य अपेक्षया विलक्षणः कश्चित् आत्मा वर्तते, सः ईश्वरः इति आशयः। सः यः ईश्वरः वर्तते सः प्राणिकर्मवशात् इदं जगत् सृजति। प्राणिनः कर्म आचरणं कुर्वन्ति, तस्य उपभोगः कर्तव्यः अस्ति, तदनुसारेण जगत् उत्पादयति इति इयं स्थितिः। एवं वैशेषिकाणां मतं वर्तते। एतदपेक्षया ईषद् विलक्षणं मतं वर्तते शैवानां। पाशुपतदर्शनम् इति कदाचित् अस्माभिः अधीतं भवति। तेषाम् अयम् आशयः वर्तते, ईश्वरः स्वतन्त्रतया एव इदं सर्वं सृजति इति। वस्तुतः एतेषां दर्शनस्य खण्डनम् आचार्याः कृतवन्तः सन्ति। बादरायणाचार्याः द्वितीय अध्यायस्य द्वितीये पादे पाशुपतदर्शनस्यापि खण्डनं कृतवन्तः सन्ति। माहेश्वरदर्शनम् इत्यपि कदाचित् नाम श्रुतं स्यात्। तत्र ईश्वरः स्वयमेव इदं सर्वं सृजति
इति एतेषाम् आशयः। तत्र ईश्वरः यदि इदं सर्वं स्वयं सृजति इति अभ्युपगम्यते तर्हि तस्मिन् केचन दोषाः वैषम्यनैर्घृण्यादिकं स्यात् इति तत्र आक्षेपः कृतः। तदनुसारेण अत्र निरीक्ष्यमाणे ईश्वराख्यं किंचित् तत्त्वम् अभ्युपगच्छन्ति शैवाः। ततः अपेक्षया अन्यः कश्चन वर्तते जीवः। सा तत्र जीवस्यापि नानात्वम् अभ्युपगच्छन्ति। एवं वर्तते स्थितिः शैवानाम्। एतदपेक्षया विलक्षणाः भवन्ति भागवताः। भागवतानां मतानुसारेण तावत् प्रकृतिसहितः विष्णुः जगत् उत्पादयति। विष्णुतत्त्वम् अभ्युपगम्य सः प्रकृतिसहितः सः इदं जगत् उत्पादयति इति इदं भागवतानां मतम्। अत्र एवं एतानि मतानि उक्तानि सन्ति। एतेषु मतेषु वस्तुतः विरोधो नास्ति इति ग्रन्थकाराणां हृदयम्। कथं विरोधो नास्ति इत्युक्ते संस्था प्रतीक उपपादन परतया एतेषाम् उन्नयनं कर्तव्यम्। प्रतीकम् इत्यस्य अर्थः आदौ ज्ञातव्यः भवति। प्रतीकं नाम कृत्स्ने किंचिद एकदेशं परिगृह्य वयं यदि उपपादनं कुर्मः तर्हि प्रतीकम् इति पदप्रयोगं कुर्मः, व्यवहारं कुर्मः। तत्र उदाहरणं वदामि। समग्रम् एकं बृहत् जनपदं वर्तते। तत्र कश्चित् एकः अंशः स्वीक्रियते पुरम् इति। पुरस्य एकः अंशः स्वीक्रियते, एकः देशः स्वीक्रियते गृहम् इति। गृहस्य एका शाला। एवमेव वस्तुतः यद आत्मतत्त्वं वर्तते तत्र आत्मतत्त्वे एव कञ्चिदेव एकम् अंशम् इमे उपपादयन्तः सन्ति। वस्तुतः किम् अस्ति इत्युक्ते वस्तुतः वेदान्तिनां तत्त्वम् एव अस्ति। अत्र कथमस्ति इत्युक्ते वेदान्तिनां मतानुसारेण एकमेव तत्त्वं वर्तते, चैतन्यम् एकमेव वर्तते। तस्य एव चैतन्यस्य उपाधिभेदात् भेदः जायते। उपाधिभेदात् कथं भेदः इत्युक्ते तत्र उभयथा भेदः क्रियते, ईश्वरः जीवः इति। वेदान्तिनां काचित् प्रक्रिया वर्तते, बिंब प्रतिबिंबवादः इति प्रसिद्धं। प्रायः विवरणाचार्याणां ग्रन्थेषु तदनुसारि ग्रन्थेषु इयं प्रक्रिया उपलभ्यते। तत्र शुद्धं चैतन्यम्, ईश्वर चैतन्यं, जीव चैतन्यम् इति अंशत्रयं वेदान्तिनः अभ्युपगच्छन्ति। शुद्धं चैतन्यं यद् वर्तते तत् बिंब प्रतिबिंब साधारणं भवति। बिंबं प्रतिबिंबम् इति उभय साधारणम् एकं चैतन्यं भवति, तद् शुद्धं चैतन्यम्। बिंबस्थाने अर्थात सूर्यस्य प्रतिबिंबः इति स्वीक्रियते चेत् सूर्यस्थाने बिंबस्थाने तिष्ठति ईश्वर चैतन्यम्। अनन्तरं तस्य एव सूर्यस्य यथा जलादौ प्रतिबिंबः एवमेव ईश्वर चैतन्यस्य अंतःकरण रूप उपाधौ प्रतिबिंबः यः वर्तते अथवा अविद्या रूप उपाधौ यः प्रतिबिंबः वर्तते तस्यैव नाम जीवः इति। यदि तावत् जीवाः अनेके इति उपपादनीयमस्ति तर्हि अंतःकरणम् उपाधिः इति स्वीकर्तव्यम्। यदि जीवः एकः इति उपपादनीयमस्ति तर्हि अंतःकरणम् उपाधिः इति स्वीकर्तव्यम्। एवम् उपाधिभेदात् एव जीवस्य नानात्वम् उपपादनीयम् इति एतेषां वेदान्तिनाम् आशयः वर्तते। तत्र अपि ग्रन्थकारैः जीवस्य विभागः द्विधा प्रदर्शितः अस्ति। एकः अस्ति प्रत्यगात्मा इति, द्वितीयः शारीरात्मा इति। तत्र उदाहरणम् उक्त्वा समन्वयं करोमि। सूर्यस्य प्रतिबिंबः क्षम्यतां सूर्यस्य किरणाः आगच्छन्ति, समग्रदेशं व्याप्नुवन्ति, समग्रदेशं व्याप्य तिष्ठन्ति। एवमेव
ईश्वर चैतन्यस्य यः चिदंशः वर्तते सः देहे अपि अस्ति, सः चिदंशः एव प्रत्यगात्मा इति कथ्यते इति एतेषां ग्रन्थकाराणाम् आशयः। द्वितीयं वर्तते शारीरात्मा इति। शारीरात्मा इत्यस्य कः अर्थः इत्युक्ते यदा सूर्यः जले सूर्यस्य प्रतिबिम्बः जले पतति तदानीम् एकः प्रतिबिम्बः जातः खलु। एवमेव अंतःकरणरूप उपाधौ अथवा अविद्यारूप उपाधौ ईश्वरस्य यः प्रतिबिम्बः सः शारीरात्मा इति कथ्यते। एवं ईश्वरः जीवः इति विभागद्वयं, जीवे पुनः विभागद्वयं प्रत्यगात्मा शारीरात्मा इति। एवं उपाधिवशात् एव भेदः वस्तुतः भेदो नास्ति। तत्र उदाहरणार्थं श्रुतिम् अपि प्रमाणत्वेन प्रदर्शयन्ति, क्षम्यतां, श्रुतिम् अपि तत्र प्रमाणत्वेन प्रदर्शयन्ति। वायुर्यथैको भुवनं प्रविष्टः रूपं रूपं प्रतिरूपो बभूव एकस्तथा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो बहिश्च इत्येवम् एकः एव वायुः अन्यत्र अन्यत्र देहे प्रविष्टः प्राणः अपानः इत्यादि शब्देन यथा व्यवह्रियते इत्थमेव एकः चेदपि आत्मा अन्यथा अन्यथा व्यवह्रियते, अन्य अन्य नाम्ना व्यवह्रियते। एवं ग्रंथकाराः सर्वान् पक्षान् उपस्थाप्य ततः वदन्ति आपाततः अत्र भेदः वर्तते, परन्तु आत्मतत्त्वं यद् वर्तते तद् वस्तुतः नैव विद्यते। एकस्य एव आत्मनः उपाधिभेदात् भेदव्यवहारः दार्शनिकैः क्रियमाणः अस्ति, वस्तुतस्तु भेदो नास्ति। एवं सर्वेषामपि दार्शनिकानाम् आत्मतत्त्वे विरोधो नास्ति इति एतेषां ग्रन्थकाराणाम् आशयः वर्तते। एवं विचारम् उपस्थाप्य अहं मम वाग्व्यापारात् उपरमं प्राप्नोमि। यदि कथनवेलायां कश्चित् दोषः जातः अस्ति तर्हि क्षम्यताम् इति उक्त्वा अहं विरामं प्राप्नोमि।